श्रीमन्नारायणीयम् दशकम् 31 प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन् अतितरचयन् अञ्जलिम् सञ्जगाद मत्तः किम् ते समभिलषितम् विप्रसूनो वदत्वम् वित्तम् भक्तम् भवनमवनीम् वापि सर्वम् प्रदास्ये तामक्षीणाम् बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकम् शमयितुमना दैत्यवंशम् प्रशंसन् भूमिम् पादत्रयपरिमिताम् प्रार्थयामासिथत्वम् सर्वम् देहीति तु निगदिते कस्य हास्यम् न वात्स्यात् विश्वेशम् माम् त्रिपदमिह किम् याचसे बालिशस्त्वम् सर्वाम् भूमिम् ऋणुकिममुनेत्यालपत्वाम् सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धम् चासा वगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्त्येऽस्मिन् वरद भवते दातु कामेऽथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तम् मामादेयम् हरिरयमिति व्यक्तमेवाबभाषे याचत्येवम् यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदैतया दत्तपाद्याय तुभ्यम् चित्रम् चित्रम् सकलमपि स्तप्रार्पयत्तोयपूर्वम् निस्सन्देहम् दितिकुलपतौ त्वय्यशेषार्पणम् तत् व्यातन्वाने मुमुचु ऋषयः सामराः पुष्पवर्षम् दिव्यम् रूपम् तव च तदिदम् पश्यताम् विश्वभाजाम् उच्चैरुच्चैरवृध तवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रम् निजपदगतम् पुण्डरीकोद्भवोऽसौ कुण्डीतो यै रसिचदपुनात्यज्जलम् विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीम् निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायम् वसति पुरतो यद्वशात् प्राग्दिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पाताळमापुः पाशैर्बद्धम् पतगपतिना दैत्यमुच्चैरवादीः तार्तीयीकम् दिशममपदम् किं न विश्वेश्वरोऽसि पादम् मूर्ध्नि प्रणय भगवन् इत्यकम्पम् वदन्तम् प्रह्लादस्तम् स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलम् दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वन्त पश्चात् मत्सायुज्यम् भजत पुनरित्यन्वगृह्णा बलिम् त्वम् विप्रैः सन्तानितमखवरः पाहि वातालयेश श्रीहरये नमः।